नमो अरहंतानम ओम ह्रीं ओम नमो सीतानम ओम ह्रीं ओम नमो आयर्यानम ओम ह्रीं ओम नमो उवचायानम ओम ह्रीं ओम नमो लोय सबसहुनम एसो पंच नमोकारो सर्व पावपनाशनो मंगलानंच सर्वेसिं परमं हवै मंगलम् मंगलानंच सर्वेसिं परमं हवै मंगलम् उपसक्कहरं पासं वन्दामि कम्मगणमोक्तं विषहर विषनिन्नाथं मङ्गलकल्याण आवासं विषहर पुल्लिङ्गमन्तं कण्ठे धारे जोतयामणो तस्य गहनो गमारी दुष्टजराजन्ति वसामम् चित्रौ दूरे मन्तो तुजपनामो विबहुफलो होई नरदिरियेषु विजीवा पावन्ति न दुःखदोहगम् दुह सम्मत्ते लते चिन्तामणि कप्पपायव बह्ये पावन्ति अविज्ञेनं जीवा अयरामरं ठानम् इह सन्तो महायस भक्ति भरने परे नहीं अयेन तादेव दिज्जबोहिं भवे भवे पास जिन चंद तादेव दिज्जबोहिं भवे भवे पास जिन चंद. तृतीय स्मरण श्री संतिकरम स्तवनम शांतिनाथ भगवाननी मंगलमय स्तुति. शांतिनाथ भगवान संपूर्ण विश्वने सुख અને શાંતિ અર્પણ કરનાર દેવાધિદેવ તીર્થંકર તેમનું સ્મરણ. સંતિકરમ સંતિજનમ જગશરણમ જય શ્રી દાયારમ સમરામી ભક્તપાલગ નિવાની ગરુડ કૈસેવમ ઓમ સ નમો વિપ્પોસૈ પત્તાનમ સંતિ સામી પાયાનમ જ્રોમ સ્વાહા મંતેનમ સવ્વા શિવ દુર્ય હરનાનમ ઓમ સંતિ નમોકારો કેલો સૈ માઈ લદ્ધિ પત્તાનમ શ્રોમ હ્રીમ નમો સવ્વો સૈ પત્તાનમ ચ દે શ્રીમ વાણી તિહુવન સામીની શ્રીદેવી જકરાય ગણપિડગા ગહદિસી પાલ સુરેન્દા સયા વિરક્કંતુ જિન ભત્તે રક્કંતુ મમ રોહિણી પન્નત્તિ વજ્જ સિંકલાય સયા વચ્ચંકુશી ચક્કેસરી નરદત્તા કાલી મહાકાલી ગૌરી ગંધારી મહજાલા માનવીય વૈરુટ્ટા અચ્યુતા માનસિયા મહામાનસિયા ઓ દેવીઓ જખ્ખા ગોમુહ મહજખ્ખ तिमुह चक्के सतुम्बुरु कुसुमो मायंग विजय अजया बंबो मनोसुर कुमारो चम्मुह पयाल किन्नर गरुलो गंधवतः यचक्खिंदो कुबर वरुणो ब्यूडी गोमेहो पासमायंगा देवीओ चक्केसरी अजया दुर्यारी काली महाकाली अच्युय संता जाला सुतारया सोय सिरिवच्चा चंदा विजयं कुंसी पन्न इत्ते निव्वानि अच्युया धरणी वैरुट्ट चुत गंधारी अंब पौमा वही सिद्धा इह तिथ रक्कन रया अन्ने विसुरा सुरेय चौहावी वंतर चोयिनी पमुहा कुनंतु रखम सया अम्मम कुनंतु रखम सया अम्मम एवं सुदिति सुरगण सह्यो संगस संति जिन चंदो मच्छवि करे रखम मुनि सुंदर सूरि तुय महिमा इय संतिनाह सम्मदिति रक्कम सरैति कालम जो सवो वद्दवरहियो सलहै स्वसंपयं परमं सलहै सुहसंपयं परमं तव गच्छ गयन दिनयर जुगवर सिरि सोम सुंदर गुरुणम सुपसाय लत्त गणहर विद्या सिद्धि बनैसी सो. चतुर्थ स्मरण श्री तिजय बहुत स्तोत्रम અત્યંત પ્રભાવશાળી કલ્યાણ અને મંગલકારી શ્રી तिजय बहुत स्तोत्रम. चतुर्थ स्मरण तिजय बहुत पयासय अट्ट महापाड़ी हेरजुत्तानम समय कीर्तटियानम सरेमि चक्कम जिनिंदानम वनवीसाय असिया वनरस पन्ना सुजिनवर समूहो नासेहु सयल दुर्यम भवियानम भक्तिजुत्तानम नासेहु सयल दुर्यम भवियानं भक्तिजुत्तानं वीसापनयालाव्य तीसापन्नत्तरिजिनवरिन्दा गहभूय रकसायिनी गुरुव
सगंपणा संतु सत्तरिपनती साव्य सत्ति पंचेव जिनगणो एसो वाही जल जलन हरि करी चोरारी महाभयम हरऊ पन्नायन सेवय पन्नत्तितहय चेव चालीसा रक्षन्तु मे शरीरम देवासुरपणमियासीता रक्षन्तु मे शरीरम देवासुरपणमियासीता ॐ हर हुं ह सरसुं स हर हुं ह तहय चेव सरसुं स आलीह्य नाम गब्बं चक्कंकिर सवोपत्तम् ओम रोहिणी पन्नती वच सिंकला तहय वज्जंकुसिया चक्केसरी नरदत्ता काली महाकाली तह गौरी गंधारी महज्जाला मानवी वैरुट्ट तहय अच्युता मानसी महामानसिया विचा देवी ओ रक्कंतु मानसी महामानसिया विचा देवी ओ रक्कंतु पंचदश कम भूमिषु उत्पन्नं सत्तरि जिनानं सयं विविहरयनायि वन्नो वसोहियं हरवु दुर्यायिं 34 ऐसय जुया अट्ट महापाडी हेर कै सोहा तिथयरा गय मोहा छाये वापयतेनम ओम वर कणय संख विद्युम मरगय घन सन्निहं विगय मोहम सत्तरि संयम जिनानं सव्वामर पूयं वंदे स्वाहा ओम पवन वैमानवंतर 24 विमानवासी जेके विदुट्ठ देवासे सभे समंतु मम स्वाहा चंदन कपूरेणं फलैलिः ऊन खालियं पियं एकंतरायि गह भूय सायिनि मुग्गं पनासेयि ये सत्तरि संयम जंतं सम्मं मंतं दुवारि परिलिह्यं दुर्यारि विजयवंतं निब्बन्तं नित्यमच्चेह दुर्यारि विजयवंतं निब्बन्तं नित्यमच्चेह श्री नमिऊन स्तोत्रम पंचम स्मरण नमिऊन पनय सुरगण चूडामणि किरण रंजियं मुनिनो चलन जुयलं महाभय पनासनं संतवं उच्चं सरिय कर चरण नहमुह निबुद्धनासा विवन्नलायन्ना कुट्ठ महारोगानल पुलिंगनी दज सवंगा ते तुह चलनाराहण सलिलंजली सेय उड्डी उपछाया वनदव दत्तागिरी पायव पत्ता पुनो लक्ष्मीं दुव्वाय खुबिय जलनिः उब्बड्ड कल्लोल भीषणारावे संबंध भय विसंचुल निचामय मोकवावारे अविदलीय जानवत्ता खणेन पावन्ति इच्छियं कूलं पासजिन चलन जुयलं नित्यं चियजेन मंदिनरा पार्श्वनाथ भगवानना चरण कमल એની ભક્તિ આરોગ્ય પ્રદાન કરનાર છે ખર પવનોદય વનદવ જાલાવલી મિલિય સયલ તુમ ગહને દચ્છંત મુત મય વહુ ભીષણ રવ ભીષણમ મિવણે જગગુરુનો કમજુગલમ નિવાવ્ય સયલતિહુ અનાભોયમ જે સંભરંતિ મનુયા નકુનૈ जलनो भयं ते सिं विलसंत भोग भीषण पुरियारुण नयन तरल जिहालम उग्गम भुयंग नव जलय सत्तहं भीषणायारम मन्नन्ति कीड सरिसं दूर परिचूड विसम विसवेगा तुह नामकर फुड सिद्ध मंत गुरुवानरालोय अडवी सुभिल्ल तक्कर पुलिंद सद्दूल सद्द भीमासु भय विहुर उन्न कायर उल्लूर्य पहिय सत्थासु अविलुत्त विहवसारा तुह नाह प्रणाम मत वावारा ववगय विकासिकम पत्ताह्य इच्छियं थानं पच्चलियानल नयनं दूरवियार्य मुहं महाकायं नः कुलिस घाय वियलिय गैन्द कुम्भस्थलाभूयं पनयस सम्भम पत्तीव
नह मणिमाणिक पडिमस तुह वयन पहरण धरा सिंहं क्रुद्धं पिन गणन्ति ससिधवल दंत मुसलं दीह करुल्लाल उड्डि उच्चाहं महुपिंग नयन जुयलं ससलिल नवजल हरारावं भीमं महाग इंदं अच्छासन्नं पितेन विगणन्ति जेतुं चलन जुयलं मुनिवैतुंगं समल्लीना समरमिति खग्गा भिग्गाय पविद्ध उद्दुयक बंधे कुंत विनिभिन्न करिकलह मुक्क सिक्कार पौरम्मि नित्य दप्पुद्धर रिऊ नरिंद निवहा बडाज संधवलम पावंती पावपसमीन पासजिन तुह प्रभावेन પાર્શ્વજનેશ્વર દેવના ભક્તિનું મહાન ચમત્કારપૂર્ણ પ્રભાવ છે. રોગ જલ જલન વિસહર ચોરારી મહિન્દ ગયરણ ભયાહિમ પાસજિન નામ સંકીર્તનેન પસમંતિ સવાહિમ. પાર્શ્વનાથ ભગવાનની સ્તુતિ અને ગુણ સંકીર્તનથી બધા ભય દૂર થાય છે. એવમ મહાભયહરમ પાસજિનિંદસ્ત સંતવમયારમ. મહાભયંકર ભયને હરણ કરનાર પાર્શ્વનાથ જિનેશ્વર ભગવાનનું આ સ્તવન છે. ભવ્ય જનાનંદયરમ કલ્યાણ પરંપર નિહાનમ. ભવ્યજનોને આનંદ પ્રદાન કરનાર કલ્યાણ પરંપરાનું નિધાન આ પરમ ગુણ સંકીર્તન છે. રાય ભય જકરક્ષસ કુસુમિન દુસ્સવોનરિક પીડાસુ સંજાસુ દોષુ પંથે ઉવસગ્ગેત હયરણીસુ જો પઢઈ જોયની સુનઈ તાણમ કૈનોયમાણ તુંગસ પાસો પાવમ પસમેવું સયલ ભુવનચ્ય ચલનો. સકલ વિશ્વ અર્ચા કરે છે, પૂજા કરે છે જેમના ચરણની, એવું આ મંગલમય સ્તવન આના રચયિતા આચાર્ય માણતુંગસુરી છે. ઉવસગ્ગંતે કમઠાસુરમ નિજાનાવો જો ન સંચલિયો સુર નર કિન્નર જુવૈહિમ સંતો જય ઉપાસજિનો એય સમજયારે 18 અક્ષરે હિમ જો મંતો જો જાને સો જાયઈ પરમ પયત્થમ પુરમ પાસમ પાસઃ સમરન જો ગુણઈ સંતુષ્ટય એન અટ્ટુત્તર સય વાહી ભય નાસઈ તસ્સ દૂરેન. પાર્શ્વનાથ પ્રભુનું સ્મરણ સંતુષ્ટ હૃદયથી આનંદપૂર્ણ હૃદયથી જે પ્રભુ પાર્શ્વનાથનું સ્મરણ કરે છે તેના 108 ભયો સમસ્ત ભયો દૂરથી જ દૂર થઈ જાય છે. અર્થાત જે પ્રભુનું સ્મરણ કરે છે કોઈ ભય એના પાસે આવી શકતું નથી. અત્યંત આનંદમય મંગલમય. છઠ્ઠું સ્મરણ શ્રી અજિત શાંતિ સ્તવનમ. મહાપ્રભાવશાલી છઠ્ઠું સ્મરણ શ્રી અજિત શાંતિ સ્તવનમ. અજયમ જેય સર્વભયમ સંતિમ ચ પસંત સર્વગય પાવમ જય ગુરુ સંતિ ગુણ કરે દોવે જિનવરે પનિવયામી ગાહા વવગય મંગલ ભાવે તેહમ વિવુલ તવ નિમ્મલ સહાવે નિરુવમ મહ પ્રભાવે તો સામી સુદિત સભાવે ગાહા સવ દુઃખ પસંતિનમ સવ ભાવ પસંતિનમ તયા અજય સંતિનમ નમો અજય સંતિનમ સિલોગો અજય જિન સુહ પવર્તનમ તવ પુરીસોત્તમ નામ કીર્તનમ તહય ધીમહિ પવર્તનમ તવ યજિનોત્તમ સંતિ કીર્તનમ માગહિયા કિરિયાભિ સંચીય કમ્મ કિલેશ વિમુખયરમ અજયમ નિજયમ ચ ગુણેહિમ મહામુનિ સિદ્ધિગયમ. અજયસ્ય સંતિ મહામુનિનો વિહસંતિ કરમ સયયમ મમ નિવૃય કારણમ ચ રમંસનયમ આલિંગનયમ પુરીસા જય દુઃખ વારણમ જય વિમગ્ગ સુખ કારણમ
अजयं संतीं च भाववो अभय करे शरणं पवज्जः માગહિયા. હે ભક્તજનો, જો દુઃખનું નિવારણ કરવું હોય અને અનંત સુખ, અનંત શક્તિ અને અનંત સુખને પ્રાપ્ત કરવું હોય તો અચિતનાથ ભગવાન અને શાંતિનાથ ભગવાન નું ભાવપૂર્વક સ્મરણ કરો. અરઈ રઈ તિમિર વિરહિય મુવરય જર મરણમ સુર અસુર ગરુલ ભુયગવહી પયય પનિવય્યમ અજિયમહમવિય સુનયનય નિવુણ મભયકરમ શરણ મુવર્ય ભુવિ દિવિજ મહિયમ સયય મુવણ મે સંગયયમ તમ ચ જીનોત્તમોત્તમ નિતમ સતધરમ અજ્જવ મદ્દવ ખંતિ વિમૂર્તિ સમાહિનિહિમ સંતિકરમ પ્ರಣમામિદમોત્તમતીતયરમ સંતિ મુનિ મમ સંતિ સમાહિવરમ દિસવો સુવાણયમ સાવતિ પૂવપત્યમ ચ વરહતિ મત પસત વિત્તિન સંતિયમ સ્થિરસરિ ચ વચ્ચ મયગલ લીલાયમાન વરગંધહતિ પત્તાણ પથ્યમ સંતવારિહમ હતિ હત બાહુમ દંત કનગ રુયગ નિર્વહય પિંજર પવર લખનો વચ્ય સોમચારુ રૂવમ સુઈ સુહમણા વિરામ પરમ રમણી ચ વરદેવ દુંદુહિ નિનાય મહુરયર સુહગિરમ વેડો અજિયમ જ્યારિગણમ જય સર્વભવમ ભવો હરિ ઉપણમામ્યહમ પયવો પાવમ પસમેવ મે ભયમ રાસાલુદ્ધવો ગુરુજન વયહતિ નાવર નરિસરોપણમમ તવો મહાચક્રવર્તિ ભોયે મહાપભાવો જો પાવતરી પુરવર સહસ્રવર નગર નિગમ જનવય વૈ બત્તીસા રાયવર સહસ્રાનુગાય મગ્ગો 14 વર રયન નવ મહાનિ 64 સહસ પવર જુવ ઇન સુંદર વૈ જુલસી હય ગય રહ સહ સય સહસ્સામી છન્ન વૈ ગામ કોડી સામે આસી જો ભાર હમ્મી ભયવમ વેદ્દવો તમ સંતિમ સંતિકરમ સંતિન્નમ સવવયા સંતિમ તુનામિ જિનમ સંતિમ વિહે ઉમે રાસાનંદી યયમ ઇક્ખાગ વિદેહ નરિસર નરવસહા મુનિવસહા નવસારય શશિ સકલા નન વિગય તમા વિહુરયા અજુ ઉત્તમ તે ગુણેહિ મહામુનિ અમ્યવલા વિવલકુલા પદમામિ તે ભવ ભયમૂરન જગ શરણા મમ શરણમ ચિત્તલેહા દેવદાન વિંદ ચંદ સૂર વંદ હત તૂત જીત પરમ લતરૂવ દંત રૂપ પટને પટસેય શુદ્ધ નિદ ધવલ દંત પંતિ સંતિ સતિ કીર્તિ મૂર્તિ જ્યુતિ ગુતિ પવર દિત તેય વંદ દેય સવલોય ભાવિયપ ભાવ નેય પૈસમે સમાહિમ નારાયવો વિમલ સસી કલૈરેય સોમમ વિતિમિર સૂર કરૈરેય તેયમ યસ વૈ ગનૈરેય રૂવમ ધરણીધર પવરૈરેય સારમ કુસુમલયા સત્તે સયાજયમ સારિરેય વલયજયમ તવ સંજમેય અજયમ એસ સુનામી જિનમ અજયમ ભુયગ પરિરિંગિયમ સોમ ગુણેહિમ પાવૈના તમ નવસરય સસી તેય ગુણેહિમ પાવૈના તમ નવસર યરવિ રૂવ ગુણેહિમ પાવૈના તમ તિયસ ગનવૈ સાર ગુણેહિમ પાવૈના તમ ધરણીધર વૈ ખિજ્જયમ તિત્તવર પવતયમ તમરયરહિયમ ધીરજન તુયચ્યમ ચુય કલી કલુસમ સંતિ સ્વપવતયમ વિગરણપયો સંતિ મહમ મહામુનિમ શરણમ મુવન મે લલીયયમ વિનવો નય સિરિરૈ અંજલિ ઋષિગણ સંતયમ તિમિયમ વિભુહાહિ વદન વૈ નર વૈ ત્વયમહિ અચ્યમ બહુસો ઐરુગય સરય દિવાયર સમહ્ય સપવમ તવસા ગયનંગન વિયરન સમુય ચારણ વંદિયમ શિરસા કિસલય માલા અસુર ગરુલ પરિવંદિયમ કિન્નરો રગન મંસિયમ દેવ કોડી સય સંત્રિયમ સમણ સંગ પરિવંદિયમ સુમુહમ અભયમ અનહમ અરયમ અરુયમ અજિયમ અજિયમ પયવો પરમે વિજ્જુ વિલસિયમ આ ગયા વર વિમાન દિવ્ય કનગ રહતુરય
महकर सयेहिं हुलियं ससंभमो अरण कुबिय लुलिय जलकुंडलं गयतिरिडसो हंत मौलिमाला वेदौ जंसुर संगा सासुर संगा वेर विभूता भक्ति सुचुता आयर भूषिय संभम बिंदिय सुत सुविम्य सौबलोभा उत्तम कंचन रयन परूविय भासुर भूषण भासुरी यंगा गाय समोनय भक्ति वसागय अंजलि पेसिय शीस प्रणामारयण माला वंदी ऊन तो जिनं तिगुणमेवय पुनोपयाहिनं प्रणमि ऊनय जिनं सुरासुरा पमोहिया सभवनाहिं तोगया कित्तयम् तं महामुनि महं पिपञ्जलि रागदोषभय मोहवज्यं देवदानव नरिन्दवन्द्यं सन्तिमुत्तमं महातवं नमं चित्तयम् अम्बरतरवीयारनियाहिं ललिय हंस बहुगामनियाहिं पीन सोणितन सालनियाहिं सकल कमलदल लोयनियाहिं दिवयम् पीण निरंतर थनवर विणमिय गायलयाहिं मणिकंचन पसिरिल मेहल सोहिय सोनितडाहिं वर किंकिनी नेवुरसति लय वलय विभूषणियाहिं रईकर चौर मनोहर सुंदर दंसनियाहिं चित्तकरा देव सुंदरीहिं पाय वंदियाहिं वंदियाय जसते सुविक्रमाकमा अपनो निडाल एहिं मंडनोदर पगार एहिं केहिं वियवंगतिलय पत्तलेह नाम एहिं चिल्लयेहिं संगयं गयाहिं भक्ति सन्निविष्ट वंदना गयाहिं हुंतिते वंदिया पुनो पुनो नारायवो तमहं जिनचंदं अजियं जियमोहं दुव सव्व किलेशं पयवो प्रणमामि नंदिययं तुय वंदिय यस्सारिसि गणदेव गणेहिं तो देव बभूहिं पयवो प्रणमियस्सा जस्स जगोत्तम शासन अस्सा भक्तिवसागय पिंडिय याहिं देववरच्छर सा बहुयायिं सुरवर रैगुण पंडिय याहिं भासुरयं वंश सद्दतंति ताल मेलिये पिमुकराभिराम सद्दमीतये कय समाननेय शुद्ध सज्ज गीय पाय जाल घंटियाहिं वलय मेहला कलावनेवुरा विराम सदमीसैकय देवनद्याहिं हाव भाव विपमपगार एहिं नच्चि ऊन अंगहार एहिं वंदियाय जसते सुविक्रमाकमा तयं तिलोय सव्व सत्त संतिकारयं वसंत सव्व पावदोष मे सहं नमामि सन्तिमुत्तमं जिनं नमामि सन्तिमुत्तमं जिनं नारायवो सत्त चामर पडाग जुय जव मंडिया जय वर मगर तुरय सिरिवच्च सुलंचना दीव समुद्र मंदर दिसागय सोहिया सत्यव सहसीह रह चक्रवरंकिया ललीययम् सहावलट्टा समप्पयिता अदोष दुट्टा गुणेहिं जिट्टा पसाय सिट्टा तवेन पुट्टा सिरिहिं इट्टा दिसिहिं जुट्टा वाणवासिया ते तवेन द्वय सब पावया सब लोय ह्य मूल पावया सद्वया अजय संति पायया कुन्तु मे शिव सुहान दायया अपरांतिका एवं तव बल विपुलं त्वयं मये अजियं संति जिन जुयलं तव ववगयकं रयमलं गयिं च गयं सासयं विपुलं गाहा तं बहुगुणप्रसायं मुखसुहेन परमेन अभिसायं नासेवु मे विसायं कुनवूय परिसा विप्रसायं गाहा तं मोहे उयनन्दिं पावे उयनन्दिमभिसेनमभिनन्दिं परिसाव्य सुहनन्दिं मम यदिसौ संजमे नन्दिं गाहा पक्ष्य चाउ मासीय संवत्सर्ये अवश्य बनियवो पक्ष्य चाउ मासीय संवत्सर्ये अवश्य बनियवो सोयवो सव्वेहिं उवसद्द निवारणो एसो सोयवो सव्वेहिं उवसद्द निवारणो एसो
दुःखे दूर કરનાર અત્યંત પ્રભાવશાળી અજિતનાથ અને શાંતિનાથ ભગવાનનું સ્મરણ બધાએ હંમેશા કરવું જોઈએ અને સાંભળવું જોઈએ. સો યવ્વો સવ્વેહિમ ઉવ સક્ક નિવારણો એસો જો બઢઈ જો યનિ સુનઈ ઉભવો કાલંપિ અજય સંતિ તયમ નહુ હુંતિ તસ્સ રોગા ઓવોપન્ના વિનાશંતિ જય ઈચ્છઃ પરમપયમ અહવા કીર્તિમ સુવેત્તડમ ભુવને તાતે લોકોદ્ધરણે जिनवयने आयरं गुणः जय इच्छः परमपयम् अहवा कीर्तिं सुवेत्तडं भुवने ताते लोकोद्धरणे जिनवयने आयरं गुणः इति अजित शांति स्तवनम्. सप्तम स्मरण भक्तामर स्तोत्र महाप्रभावशाली आदिनाथ भगवानની સ્તુતિ. રચયિતા છે આચાર્ય શ્રીમાન ગંગ. ભક્તામર પ્રતમૌલિમણિ પ્રભાણામુદ્યોતકમ દલિત પાપતમો વિતાનમ સમ્યક પ્રણમ્ય જિન પાદ યુગમ યુગાદાવાલંબનમ ભવજલે પતતામ જનાનામ યસ્સંસ્તુત સકલ વાङ्मय તત્વબોધાદુદ્ભૂત બુદ્ધિપટુ વીજર લોકનાથૈ સ્તોત્રૈ જગત્રિતય ચિત્તહરૈરુદારે સૌષ્યે કિલાહમપિ તમ પ્રથમં જિનેન્દ્રમ सोषे किलाहमपि तं प्रथमं जिनेन्द्रं बुद्ध्या विनापि विबुधार्चितपादपीठ सोतुं समुद्यतमतिर्विगतत्रपोहं बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्या क इच्छति जनसहसा गृहीतुं वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षम सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनखचक्रम् को वा तरीतुमलमम्बुनिदिम्बुजाभ्याम् सोहम तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगत शक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रं नाप्येति किं निज शिशो परिपालनार्थमल्पश्रुतं श्रुतवतां परिहासदाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मां यत् कोकिल किल मदौ मधुरं विदौति तच्चाम्रचारुकलिकानिकरैकहेतु त्वत्संस्तवेन भव सन्तति सन्निबद्धं पापं क्षणात् क्षयमुपैति शरीरभाजाम् आक्रांत लोकमलिनीलमशेषमाशु सूर्यांशु भिन्नमिव शार्वर मंदकारं मत्वेति नाथ तव संस्तवनं मयेद मारब्धते तनुध्यापि तव प्रभावाचेतो हरिष्यति सतां नलिनीदलेषु मुक्ता फलद्युतिमुपैति ननूद बिन्दु आसां तव स्तवनमस्क समस्तदोषम् पत्रं कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरण कुरुते प्रभैव पद्माकरेषु जलजानि विकाशभाञ्जी नात्यद्भुतं भुवनभूषण भूतनाथ भूतैर्गुणैर्भुवि भवन्तमभिष्टुवन्त तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं यैह नाथ समं करोति दृष्ट्वा भवन्तमनिमेष विलोकनीयम् नान्यत्र दोषमुपयाति जनस्य चक्षु पीत्वापय शशिकर द्युति दुग्ध सिन्धौ क्षारं जलं जलनिधे रसितुं क इच्छेत् यै शान्तरागरुचिभिः परमाणुभिः स्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु ते प्रणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति वक्त्रं क्वते सुरनरोरगणेत्रहारी निःशेषनिर्जितजगत्रितयोपमानम् बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पं सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रितास्ति जगदीश्वरनाथमेकं कस्तान् निवारयति सञ्चरतो यथेष्टं चित्रं किमत्र यदि ते धृतशाङ्गनाविर्नीतं मनागपि मनो न विकारमार्गं कल्पान्तकालमरुता चलिताचलेन किं मन्दराद्रि शिखरं चलितं कदाचित् निर्धूमवर्जिरपवर्जित तैलपूर कृत्स्नं जगद्वयमिदं प्रकटीकरोषि गम्यो न जातुमरुतां चलिताचलानां दीपो परस्वमसिनाथ जगत प्रकाश. हे प्रभु, संपूर्ण जगत में प्रकाशित करना आप विलक्षण अप्रतिम मंगलमय दीपक जो नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोषि सहसा युगपज्जगन्ति नाम्भोधरोदर निरुद्ध महाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्र लोके सूर्यातिशायि महिमासि मुनीन्द्र लोके. हे प्रभु, आदिनाथ भगवान
આપનો મહિમા અનેક અનેક સૂર્યોથી પણ વધારે છે. નિત્યોદયમ દલિતમોહમહાંધકારમ ગમ્યમ ન રાહુવદનસ્ય ન વારિદાનામ વિભ્રાજતે તવ મુખાબ્જમનલ્પકાંતિ વિદ્યોતયજગતપૂર્વ શશાંકબિંબમ કિમ શર્વરીષુ શશિનાન્યવિવસ્વતા વાયુષ્મન્મુખેન્દ્રદલિતેષુ તમસ્સુ નાથ નિષ્પન્નશાલિવનશાલિની જીવલોકે કાર્યમ કિયज्जलधरे जलभारनं रयि ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मनिषु याति यथा महत्त्वं नैवं तु काच सकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव द्रष्टा द्रष्टेषु येषु हृदयम् त्वयि तोषमेति किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्या सुतं त्वदुपमं जननी प्रसूता सर्वादिशो ददति भानि सहस्ररश्मिं प्राच्येव दिग्जनयति सुरदंशुजालम् स्वामामनन्ति मुनय परमं पुमांसमादित्यवर्णममलं तमस परस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्य शिव शिवपदस्य मुनीन्द्रपन्था त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्मानमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्त्वमेव विविधार्जितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रय शङ्करत्वात् धातासि धीरशिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमः त्रिभुवनार्तिहराय नाथ. ત્રણ જગતના દુઃખને દૂર કરનાર આદિશ્વર ભગવાન, હે પ્રભુ, તમને વંદન, તમને પ્રણામ. તુભ્યં નમઃ ક્ષિતિતલામલભૂષણાય, તુભ્યં નમઃ શ્રી જગતઃ પરમેશ્વરાય, તુભ્યં નમો જિનભવો દધિશોષનાય, તુભ્યં નમો જિનભવો દધિશોષનાય. को विस्मयोऽत्र यदि नाम गुणैरशेषैः त्वं संश्रितो निरवकाशतया मुनीश दोषैरुपात विविधाश्रय जातगर्वैः स्वप्नान्तरेऽपि न कदा चिदपेक्षितोऽसि उच्चैरशोकतर संश्रितमुन्मयूख मा भातिरूपममलं भवतो नितान्तं स्पष्टोल्लसत्किरणमस्तकमोहिताणं बिम्बं रवेरिव पयोदर पार्श्ववर्ती सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुः कनकावदातं बिम्बं वियद्विलसदंशुलतावितानम् तुङ्गोदयाद्रिशिरसीव सहस्ररश्मे कुन्दावदातचलचामर चारुशोभं विभ्राजते तव वपुः कलधौतकान्तम् उद्यशशाङ्कशुचिनिर्झरवारिधार मुच्चैस्तटं सुरगिरेरिव शातकौम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्तमुच्चैः स्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकरजालविवृद्धशोभं प्रख्यापयत्रिजगतः परमेश्वरत्वम् गम्भीरताररवपूरितदिग्विभागत्रैलोक्यलोकशुभसङ्गमभूतिदक्षः सद्धर्मराज जय घोषण घोषकः सन्खे दुन्दुभिर्ध्वनति ते यशसः प्रवादी मंदार सुंदरन मेरु सुपारिजात संतानकादिकुसुमोत्तर वृष्टिरुद्धा गंधोद बिंदु शुभ मंद मरुद्रपाता दिव्यादिव पतति देव च साम्प्रतिर्वा शुंभत् प्रभावलय भूरि विभा विभोसे लोकत्रयद्युतिमतां द्युतिमाक्षिपन्ति प्रोद्यत् दिवाकर निरन्तर भूरि संख्या दीप्त्या जयत्यपि निशामपि सोम सौम्याम् स्वर्गापवर्गगम मार्ग विमार्गनेष्ठ सद्धर्म तत्त्वकथनैकपटुस्त्रिलोक्या दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणैः प्रयोज्यः उन्नीद्र हेम नव पंकज पुंज कांति पर्युल्लसन्नक मयूख शिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्र दत्त पद्मानि तत्र विबुधा परिकल्पयन्ति पद्मानि तत्र विबुधा परिकल्पयन्ति. इत्थं यथा तव विभूतिरभुज्जिनेन्द्र धर्मोपदेशनविदो
परस्य यादृक् प्रभादिनकृतः प्रहतान्धकारा तादृक् कुतो ग्रहगणस्य विकाशिनोऽपि श्रोतन्मदाविलविलोलकपोलमूलमत्तभ्रमरभ्रमरणाद विवृद्धकोपमैरावतापमिव मुद्दत मापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानां भिन्नेव कुम्भगलदुज्ज्वलशोणितात् मुक्ताफल प्रकरभूषित भूमिभागबद्ध क्रमगतं हरिणादिपोऽपि नाक्रामति क्रमयुगा चलसंश्रितं ते कल्पान्तकालपवनोद्धतवह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गम् विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नामकीर्तनजलं शमयस्य शेषम् रक्तीक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फनमापतन्तम् आक्रामति क्रमयुगेन निरस्तशङ्कर स्वन्नामनागदमणिरदियस्य पुंसः वल्गतरङ्गगजगर्जित भीमनाद माजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात्म इवाशुविधामुपैति कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारधरणातुरयोध भीमे युद्धे जयं विचितदुर्जय जेयपक्षात् त्वत्पादपङ्कजवनाश्रयिनो लभन्ते अम्भो निरौक्षिपितभीषणनक्रचक्र पाटीन पीठवेदोल्वन वाडवाग्रौ रङ्गतरङ्गशिखरस्थितयानपात्रास्त्रासं विहाय भवत स्मरणात् व्रजन्ति त्रासं विहाय भवतः स्मरणात् व्रजन्ति उद्भूतभीषणजलोदर भारभुग्ना शोचां दशामुपगताश्च्युत जीविताशः त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मर्त्या भवन्ति मकरद्वचतुल्यरूपाः आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिकृष्टजङ्गा त्वन्नाम मन्त्रमनिशं मनुजा स्मरन्तः सद्यः स्वयं विगतबन्धभया भवन्ति मत्तद्विपेन्द्रमृगराजतवानलाहि सङ्ग्रामवारिधिमहोदरबन्धनोत्थं तस्याशुनाशमुपयाति भयम्भ्येव यस्तावकं स्तवमिमं मतिमानधीते स्तोत्रस्प्रजं तव जिनेन्द्रगुणैर्निबद्धाम् भक्त्या मया विविधवर्णविचित्रपुष्पाम् धत्ते जनो यय्यकण्ठगतामजस्रम् तम्मानतुङ्गमवशा समुपैति लक्ष्मीः तम्मानतुङ्गमवशा समुपैति लक्ष्मीः तम्मानतुङ्गमवशा समुपैति लक्ष्मीः इति श्री भक्तामर स्तोत्रम् संपूर्णम्। पार्श्वनाथ भगवानની સ્તુતિ શ્રી કલ્યાણ મંદિર સ્તોત્રમ અષ્ટમ સ્મરણ પ્રભુ પાર્શ્વનાથની મંગલમય સ્તુતિ આઠમું સ્મરણ શ્રી કલ્યાણ મંદિર સ્તોત્રમ વસંત તિલકા વૃત્તમ રચયિતા છે આચાર્ય શ્રી सिद्धसेन दिवाकर सुरी कल्याण मंदिर मुदारम बद्ध भेदी भीताभय प्रथम निंदित मंग्रि पद्मं संसार सागर निमज्जत शेष जंतु भूतायमानमभिनम्य जिनेश्वरस्य यस्य स्वयं सुरगुरुर्गरिमाम्बुराशे स्तोत्रं सुविस्तृतमतीर्न विभुर्विधातुं तीर्थेश्वरस्य कमठस्मै धूमकेतो तस्याहमेष किल संसवनं करिष्ये सामान्यतोऽपि तव वर्णयितुं स्वरूपमस्मादृशा कथमधीश भवन्त्य धीशादृष्टोऽपि कौशिकशिशुर्यदि वा दिवान्धो रूपं प्ररूपयति किं किल कर्मरश्मे मोहक्षयादनुभवन्नपि नाथमर्त्यो नूनं गुणान् गणयितुं न तव क्षमेत कल्पान्तवान्तपयसः प्रकटोऽपि अस्मान्नीयेत केन जलधेर्ननुरथाशे अभ्युद्यतोऽस्मि तव नाथ जडाशयोऽपि कर्तुं स्तवं लसदसङ्ख्यगुणाकरस्य बालोऽपि किं न निजभावयुगं वितत्य विस्तीर्णतां कथयति स्वदीयाम्बुराशे ये योगिनामपि न यान्ति गुणास्तवेश वक्तुं कथं भवति तेषु ममावकाश जाता तदेवमसमीक्षितकारितेयं जल्पन्ति वा निजगिरा ननु पक्षिणोऽपि आस्तामचिन्त्य महिमाजिन संसवस्ते नामापि पाति भवतो
भवतो जगन्ति तीव्रातपोपहत पान्थजनान्निदाघे प्रीणाति पद्मसरस सरसो निलोपीरद्वर्तिनी त्वयि विभूषितिली भवन्ति जन्तो क्षणेन निबिडा अपि कर्मबन्धा सद्यो भुजङ्गममया इव मध्यभागमभ्यागते वनशिखण्डिनि चन्दनस्य मुच्यन्त एव मनुजा सहसा जिनेन्द्र रौद्रैरुपद्रवशतैः स्वै वीक्षितेऽपि भूस्वामिनी स्फुरित तेजसि दृष्टमात्रे चौव्रैरिवाशुपशव प्रपलायमाने त्वं तारको जिनकथं भविनां त एव त्वामुद्वहन्ति हृदयेन यदुद्धरन्त यद्वा धृतिस्तरति यज्जलमेष नूनमन्तर्गतस्य मरुतः सखिलानुभाव यस्मिन् हर प्रभृतयोऽपि हतप्रभावा सोऽपि त्वया रतिपति क्षपितक्षणेन विद्यापिता उत भुज पयसाथ येन पीतं न किं तदपि दुर्धरवाडवेन स्वामिन्नल्पगरिमाणमपि प्रपन्नात् त्वां जन्तवः कथमहो हृदये दधाना जन्मोदधिं लघुतरन्त्यतिलाघवेन चिन्त्यो न हन्त महतां यदि वा प्रभाव क्रोधस्त्वया यदि विभो प्रथमं निरस्तोद्वस्ता सदावत कथं किल कर्म चौराप्लोषत्यमूत्रे दिवाजुजरापि लोके नीलद्रुमाणि विपिनानि न किं हिमानि त्वां योगिनो जिन सदा परमात्मरूप मन्वेषयन्ति हृदयाम्बुजकोशदेशे पूतस्य निर्मलरुचेर्यदि वा किमन्यत् दक्षस्य सम्भवि पदं ननु कर्णिकाया ध्यानाजिनेश भवतो भविनः क्षणेन देहं विहाय परमात्मदशां व्रजन्ति तीव्रानलादुपलभावमपास्य लोके चामीकर त्वमचिरादिवदातु भेदा अन्तः सदैव जनयस्य विभाव्यसे त्वं भव्यै कथं तदपि नाशयसे शरीरम् एतत् स्वरूपमतमद्य विवर्तिनो हि यद्विग्रहं प्रशमयन्ति महानुभावा आत्मा मनीषि विरयं त्वदभेदबुद्ध्या ध्यातो जिनेन्द्र भवतीह भवत्प्रभाव पाणीयमप्यमृतमित्यनुचिन्त्यमानं किं नामनो विषविकारमपाकरोति त्वामेव वीततमसम्परवादिनोऽपि नूनं विभो हरिहरादिधिया प्रपन्ना किं काच कामलिभिरीशसितोऽपि शङ्को नो गृह्यते विविधवर्णविपर्ययेन धर्मोपदेश समये सविधानुभावा दासां जनो भवति ते तरुरप्यशोकः अभ्युत्कते दिनपतौ समहीरुहोऽपि किं वा विबोध मुपयाति न जीवलोकः चित्रं विभो कथमवाङ्मकवृन्तमेव विश्वपतस्य विरलासुरपुष्पवृष्टि त्वद्गोचरेषु मनसां यदि वा मुनीश गच्छन्ति नूनमद एव हि बन्धनानि क्षाणे गभीरहृदयोदधि सम्भवाया पीयूषतां तव गिरः समुदीरयन्ति पीत्वा यतः परमसम्मतसङ्गभाजो भव्या व्रजन्ति तरसाप्य जरामरत्वम् स्वामिन् सुदूरमवनम्य समुत्पतन्तो मन्ये वदन्ति शुचय सुरचामरोगा स्मै नदीं विदधते मुनिपुङ्गवाय ते नूनमूर्ध्वगतय खलु शुद्धभावा श्यामं गभीरगिरमुज्ज्वल हेमरत्न सिंहासन समियभव्यशिखण्डिन स्वामालोकयन्ति रभसेन नदन्तमुच्चैश्चामीकराद्रिशिरसेवनवाम्बुवाहमुद्गच्छता तव शितिद्युतिमण्डलेन लुप्तच्छदच्च विरशोकतरुर्बभूव सान्निध्यतोऽपि यदि वा तव वीतराग नीरागतां व्रजति को न सचेतनोऽपि भो भो प्रमादमवधूय भजध्वमेन मागत्य निर्वृतिपुरीम् प्रतिसार्थवाहमेतन्निवेदयति देव जगत्त्रयाय मन्नेन दन्नविनभस्रुदुन्दुभिस्ते उद्योतितेषु भवता भुवनेषु नाथ तारान्वितो विदुरयम् विहताधिकार मुक्ता कलापकलितोल्लसितातपत्र व्याजात्रिधा धृततनुर्ध्रुवमभ्युपेत स्वेन प्रपूरित जगत्रय पिण्डितेन कान्ति प्रतापयशसामिव सञ्चयेन माणिक्य हेमरजत प्रविनिर्मितेन सालत्रयेन भगवन्नभितो विभासि दिव्यस्प्रजोजिनमत्रितशादिपानामुत्सृज्य रत्नरचितान् विमौलिबन्धान् पादौ श्रयन्ति भवतो यदि वा परत्र त्वत्सङ्गमेषु मनसो न रमन्त एव त्वं नाथ जन्मजलधेर्विपराङ्मुखोऽपि यत्तारयस्य सुमतो निजपृष्ठलग्नान् युक्तं हि पार्थिवनिपस्य सतस्तवैव चित्रं विभो यदि कर्म विपाकशून्य विश्वेश्वरोऽपि जनपालक दुर्गतस्त्वं किं वाक्षरप्रकृतिरप्रलपि स्वमीश अज्ञानवत्यपि सदैव कथञ्चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासहेतु
प्राग्भार संभ्रतरपांशरचांशिरोषादुत्थापितानि कमटेन शटेन यानि छायापि तैस्तवननाथ हताहताशो ग्रस्तस्त्वमीभिरमेव परं दुरात्मा यद्गर्ज दुर्जितकनौगमतब्रवीमम् पश्यत्तडिन् मुसलमांसलगोरुधारं दैत्येन मुक्तमदुस्तरवारि तत्रे तेनैव तस्य जनदुस्तरवारि कृत्यं स्वस्फोर्ध्वकेशकृताकृतिमर्त्यमुण्ड प्रालम्बभृद्भयतवक्त्रविनीर्यतग्निः प्रेतव्रज प्रतिभवन्तमपीडितो यशोऽस्याभवत् प्रतिभवं भवदुःखहेतु धन्यास एव भुवनाधिपये त्रिसन्ध्यम् आराधयन्ति विधिवद्विदुतान्यकृत्या भक्तौल्लसत्पुलकपक्ष्मलदेहदेशा पादद्वयं तव विभो भुवि जन्मभाज अस्मिन्न पारभववारिनिधौ मुनीश मन्येन मे श्रवणगोचरतां गतोऽसि आकर्णिते तु तव गोत्रपवित्रमन्त्रे किं वा विपत्तिशदरी सवितं समेति जन्मान्तरेऽपि तव पादयुगं न देव मन्ये मया महितमीहितदानदक्षम् तेनेह जन्मनि मुनीश पराभवानां जातो निकेतनमहम् अतिताशयानाम् नूनं न मोहतिमिरावृतलोचनेन पूर्वं विभो सकृदपि प्रविलोकितोऽसि मर्माविदो विदुरयन्ति मामनर्था प्रोद्यग्प्रबन्धकतय कथमन्यतैते आकर्णितोऽपि मयितोऽपि निरीक्षितोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या जातोऽस्मि तेन जनबान्धव दुःखपात्रं यस्मात् क्रिया प्रतिफलन्ति न भावशून्या त्वं नाथ दुःखिजनवत्सल हे शरण्य कारुण्यपुण्यवसते वशिनां वरेण्य भक्त्या न ते मयि महेश दयां विधाय दुःखाङ्कुरोद्दलन तत्परतां विधेहि निस्सङ्ख्यसार शरणं शरणं शरण्य मा साध्य साधितरिपु प्रथितावदातम् त्वत्पादपङ्कजमपि प्रणिधान वन्द्यो वद्योऽस्मि चेद्भुवन पावन हा हतोऽस्मि देवेन्द्र वन्द्य विदिताखिल वस्तुसार संसार तारक विभो भुवनादिनाथ त्रायस्वदेव करुणारितमां पुनीः श्रीदन्तमद्य वैद व्यसनाम्बुराशे यद्यस्ति नाथवदङ्घ्रिसरोरुहाणां भक्ते फलम् किमपि सन्तत सञ्चिताया तन्मे त्वदेक शरणस्य शरण्य भूयः स्वामी त्वमेव भवनेत्र भवांतरेपी हे પ્રભુ તમારા ગુણોનું સંકીર્તન કર્યું હોય તમારી પૂજા કરી હોય તમારું દર્શન કર્યું હોય અને ભવ ભવાંતરમાં સંચિત આ પુણ્યનો ઉદય હોય તો મારી એક જ ઈચ્છા છે એક જ કામના છે હે પ્રભુ જન્મ જન્માંતરમાં તમારી શરણ પ્રાપ્ત થાઓ તમારા શરણની પૂજા કરીએ તમારા ગુણોનું સંકીર્તન કરીએ જન્મ જન્માંતરમાં બસ આજ પ્રસન્નતાપૂર્વક તમારી પૂજા કરતા રહીએ અને મનનો આનંદ પ્રાપ્ત કરતા રહીએ એ જ વરદાન અમને પ્રાપ્ત થાઓ સ્વામી ત્વમેવ ભુવનેત્ર ભવાંતરેપી તમારું શાસન પ્રાપ્ત થાય સ્વામી त्वमेव भुवनेत्र भवांतरेपि इत्थं समाहितधियो विधिवज्जिनेन्द्र सान्द्रोल्लसत्पुलककञ्चुकिताङ्गभागा त्वद्बिम्ब निर्मलमुखाम्बुजबद्धलक्षा ये संस्तवं तव विभो रचयन्ति भव्या जननयन कुमुदचन्द्र प्रभास्वरा स्वर्गसम्पदो भुक्त्वा ते विकलितमलनिचया अचिरान् मोक्षं प्रपद्यन्ते। बोलो बोलो पार्श्वनाथ भगवान की जय। नवमो स्मरण श्री बृहत् शांति स्तोत्रम। भो भो भव्या शृणुत वचनं प्रस्तुतं सर्वमेत ये यात्रायां त्रिभुवन गुरु राहता भक्तिभाज तेषां शान्तिर्भवतु भवता मर्हदादि प्रभावा दारोग्यश्री धृतिमतिकरी क्लेश विध्वंस हेतुः। भो भो भव्यलोका इह हि भरतैरावद विधेय संभवानां समस्त तीर्थकृतां जन्मन्यासन् प्रकम्पानन्तर मवधिना विज्ञाय सौधर्माधिपति सुघोषा घंटा चालनानन्तरं सकलसुरासुरेन्द्रैः सह समागत्य सविनयमरत् भट्टारकं गृहीत्वा गत्वा कनकाद्रि शृङ्गे विहित जन्माभिषेकः शान्ति उद्घोषयति यथा ततोऽहं कृतानुकार मिति कृत्वा महाजनो येन गतः सपन्था इति भव्यजनैः सह समेत्य
स्नात्र पीठे स्नात्रं विधाय शान्तिमुद्घोषयामि तत्पूजा यात्रा स्नात्रादि महोत्सवानन्तरमिति कृत्वा करणं दत्वा निशम्यतां स्वाहा ॐ पुण्याहं प्रियन्तां ॐ पुण्याहं प्रियन्तां भगवन्तो अनन्त सर्वज्ञा सर्वदर्शिन त्रिलोकनाथा त्रिलोकमयिता त्रिलोकपूज्या त्रिलोकेश्वरा त्रिलोकोद्योतकरः ओम वृषभजित संभव अभिनंदन सुमति पद्म प्रभ सुपाशु चंद्र प्रभ सुविधि शीतल श्रेयांस वासुपुत्र विमल अनंत धर्म शांती कुंतु हर मल्ली मुनि सुव्रत नमी नेमी पार्श्ववर्धमानांताः जिनाः शांताः शांतिकराः भवन्तु स्वाहा ओम मुनयो मुनि प्रवरा रिपु विजय दुर्भिक्ष कांतारेषु दुर्गमार्गेषु रक्षन्तु वो नित्यं स्वाहा ओम ह्रीं श्रीं धृति मति कीर्ति कांति बुद्धि लक्ष्मी मेधा विद्या साधन प्रवेश निवेशनेषु सुगृहीत नामानो जयन्तु ते जिनेन्द्राः ओम रोहिणी प्रज्ञप्ति वज्र श्रृंखला वज्रंकुशी प्रतिचक्रा प्रजता काली महाकाली गौरी गांधारी सर्वास्त्रा महाज्वाला मानवी वैरोट्या अक्षुप्ता मानसी महामानसी षोडश विद्या दिव्यो रक्षन्तु नित्यं स्वाहा ओम आचार्योपाध्याय प्रभृति चातुर्वर्णस्य श्री श्रमण संघस्य शांतिर्भवतु तुष्टिर्भवतु पुष्टिर्भवतु ओम आचार्योपाध्याय प्रभृति चातुर्वर्णस्य श्री श्रमण संघस्य शांतिर्भवतु तुष्टिर्भवतु पुष्टिर्भवतु ओम ग्रहाश्चंद्र सूर्यांगारक बुध बृहस्पति शुक्र शनैश्चर राहु केतु सहिता सलोकपाला सोम यम वरुण कुबेर वासवादित्य स्कंद विनायकोपेता ये चान्येऽपि ग्राम नगर क्षेत्र देवतादयस्ते सर्वे प्रियन्ताम् अक्षीण कोश कोष्ठागाराः नरपतयश्च भवन्तु स्वाहा ओम पुत्र मित्र भ्रातृ कलत्र स्वर स्वजन संबंधी बंधु वर्ग सहिता नित्यं चामोद प्रमोदकारिणः अस्मिन् शुभमण्डलायतन निवासी साधु साध्वी श्रावक श्राविकाणां रोगोपसर्ग व्याधि दुःख दुर्भिक्ष दौर्मनस्योपशमनाय शान्तिर्भवतु तुष्टि पुष्टि रिद्धि वृद्धि मांगल्योत्सवाः सदा प्रादुर्भूतानि पापानि शाम्यन्तु दुरितानि शत्रवः पराङ्मुखा भवन्तु स्वाहा श्रीमते शान्तिनाथाय नमः शान्तिविधायिने त्रैलोकस्यामराधीश मुकुटाभ्यर्चिताङ्ग्रहे शान्तिः शान्तिकरः श्रीमान् शान्तिं दिशतु मे गुरु शान्तिरेव सदा तेषाम् येषां शान्ति गृहे गृहे उन्मृष्टरिष्ट दुष्ट ग्रहगति दुःस्वप्न दुर्निमित्तादि संपादित हित संपन्नामग्रहणं जयति शान्तिः श्री संघ जगत जनपदाजादि व्राज सन्निवेशानां कौष्टिक पौरमुख्यानां व्याहरणे शान्तिं श्री श्रमण संघस्य शान्तिर्भवतु श्री जनपदानां शान्तिर्भवतु श्री राजाधिपानां शान्तिर्भवतु श्री राजसन्निवेशानां शान्तिर्भवतु श्री गौष्टिकानां शान्तिर्भवतु श्री पौरमुख्यानां शान्तिर्भवतु श्री पौरजनस्य शान्तिर्भवतु श्री ब्रह्मलोकस्य शान्तिर्भवतु ओम स्वाहा ओम स्वाहा ओम श्री पार्श्वनाथाय स्वाहा एषा शांति प्रतिष्ठा यात्रा स्नात्राद्यवसानेषु शांति कलशं गृहीत्वा कुंकुम चंदन कर्पूरा गुरु धूपवास कुसुमांजलि समेतः स्नात चतुष्किकायां श्री संघ समेतः शुचि शुचि वपुः पुष्प वस्त्र चंदनाभरणालंकृतः पुष्पमालां कंठे कृत्वा शांतिम् उद्घोषयित्वा शान्तिपानीयं मस्तके दातव्यमिति नृत्यन्ति नृत्यं मणिपुष्पवर्षं सृजन्ति गायन्ति च मङ्गलानि स्तोत्राणि गोत्राणि पठन्ति मन्त्रान् कल्याण भाजो विजिनाभिषेके शिवमस्तु सर्वजगतः परैः निरता भवन्तु सत्त्वगणाः दोषा प्रयान्तु नाशं सर्वत्र सुखी भवन्तु लोकः सर्वत्र सुखी भवन्तु लोकः
अहम तीर्थयरमाया शिवादेवी तुम्ह नयर निवासिनी अम्म शिवम तुम्ह शिवम अशिवो वसमं शिवं भवन्तु स्वाहा उपसर्गा क्षयं यान्ति चिद्यन्ते विघ्नवल्लय मनः प्रसन्नतामेति पूज्यमाने जिनेश्वरे मनः प्रसन्नतामेति पूज्यमाने जिनेश्वरे सर्वमङ्गलमाङ्गल्यं सर्वकल्याणकारणं प्रधानं सर्वधर्माणां जैनं जयति शासनं सर्वमङ्गलमाङ्गल्यं सर्वकल्याणकारणं प्रधानं सर्वधर्माणां जैनं जयति शासनं जैनं जयति शासनं जैनं जयति शासनं जैनं जयति शासनं बोलो बोलो 24 तीर्थंकर भगवान की जय जिन शासन देव की जय ओम शांति शांति